पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् क्ता इति प्रत्ययस्य प्रसाद महोदय नमस्ते स्वागतम् नमस्कारः महोदय। नमस्कारः श्रीदेवी भगिनी। गतकक्षायां वयं क्ता इति प्रत्ययस्य भानुमती भगिनी क्ता इति प्रत्ययस्य विषये पठनं समापितवन्तः। तत्र क्ता इति प्रयोगः कथं भवति इति विषये वयं ज्ञातवन्तः। क्ता इति प्रयोगः भूतकालार्थे भवति, क्वचित् कर्तृर्थे क्वचित् कर्मार्थे च भवति इति वयं ज्ञातवन्तः। प्रथमं कर्मार्थे वयं प्रयोगं कुर्मः, यतः कर्मार्थः तु सर्वेषां धातूनाम् अस्ति। केषाञ्चन धातूनां कर्तृर्थः अपि अस्ति, कर्मार्थः अपि अस्ति। अतः तस्य विस्तृतम् अध्ययनम् अधुना करिष्यामः। आदौ रूपाभ्यासः भवति। गतवान् पठितवान् इति कतिचन रूपाणि वयं जानीमः। कतिचन विशेषधातवः ये सन्ति एतेषां रूपं वयं बहुत्र न पश्यामः अथवा न श्रुतवन्तः अथवा न पठितवन्तः। तेषामपि अत्र वयम् अध्ययनं कुर्मः। पुटसङ्ख्या अस्ति 92 92। अभ्यासः 8.1 अष्टमपाठे प्रथम अभ्यासः। एतेषां तप्रत्ययान्तरूपाणि लिखता। अत्र यथा समानता अस्ति समूहः विभागः कृतः अस्ति। प्रथमं यथा इति अस्ति, उदाहरणं जि इति धातुः तत् तथैव तिष्ठति, धातुः तथैव तिष्ठति, केवलं क्ता इति अक्षरं योजयामः। यथा जि जितं, कृ कृतं, स्मृ स्मृतं स्मृत, मृ मृतं मृतं, श्रु श्रुतं श्रुत। एतेषां धातूनाम् एषः एकः समूहः। तेषां सर्वेषां धातौ परिवर्तनं किमपि न भवति, यथा अस्ति तथैव तिष्ठति, केवलम् एकम् अक्षरं नूतनतया योजयामः। इदानीं द्वितीयं पश्यामः। द्वितीयसमूहः अस्ति क्रीड्। अनन्तरसमूहः अपि अस्ति कुप् अपि। तत्र किं भवति, इकारः नूतनतया आगच्छति, अन्यत् सर्वं तथैव भवति, परिवर्तनं न भवति। तत्र इ इति एकम् अक्षरम् आगत्य तिष्ठति। यथा क्रीड् क्रीडितं, जीव जीवितं, कुप् कुपितम्। अग्रे कम्प् कम्पितं, रक्ष रक्षितं रक्षितम् इति क्रमः। एतेषां धातूनां सर्वेषामपि धातुः तथैव भवति, मध्ये इ इति एकम् अक्षरं नूतनतया आगच्छति। एते सर्वेपि सामान्यतया हलन्तधातूनाम् एषः सामान्यनियमः, जनरल् रूल्। विशेषधातूनाम् अग्रे वयं पश्यामः। अग्रे किमस्ति, एते हलन्तधातवः एव सन्ति, किन्तु अन्तिम हल् वर्णः गच्छति, చివరి హల్లు అనేటువంటిది వెళ్ళిపోయేది, గచ్చతి. యథా గమ్ గతం, గమ్ గతం, మన మతం మతం, శంకరాచార్యస్య మతం అభిప్రాయः ఇత్యర్థः, చింతనం ఇత్యర్థः, కథనం ఇత్యర్థः. మతం ఇత్యుక్తే తెలుగులో ఉన్న మతము కాదు, యాక్చువల్లీ తెలుగులో ఉన్న మతం కూడా ఒకరి యొక్క అభిప్రాయాన్ని అనుసరించేటువంటిది అనే అర్థంలో మతం ఇత్యుక్తే కస్యచన అభిప్రాయः తత్వం. శంకరాచార్యస్య మతం, గాంధీ మతం ఇది ఉదాహరణని. తత్ర మూలధాతుः కः? మన్ మన్.
मनुते अथवा मन्यते इति धातुः यः आसीत् सः। अग्रे अस्ति हन धातुः। हन धातुः किं रूपं भवति? हतं हतम् इत्युक्ते मारितं, चम्पणम् इत्यर्थः। हन धातुः हन्ति, हातः, घ्नन्ति इति तस्य रूपाणि। हन्ति इति रूपं तस्य तप्रत्ययरूपं भवति हतम् इति। अग्रे तन्न धातुः तनु विस्तारे इति धातुः, नाम सर्वत्र व्यापः इत्यर्थः, व्यापकता। तस्यापि ततम् इत्यर्थः भवति रूपं। नकारः अत्रापि गच्छति। गतं, मतं, हतं, ततम् एतानि रूपाणि भवन्ति। अनन्तरम् इत्युक्ते तनोति भवति महोदय। तनोति इति धातोः ततम् इति रूपं भवति। तनुते अपि भवति महोदय। रूपद्वयमस्ति। तनुते आत्मनेपदिरूपं, तनोति इति परस्मैपदिरूपम्, उभयपदी अस्ति सः। धन्यवादः। इदानीम् एतेषां दीर्घः भवति। श्रमधातुः परिश्रमति इति धातुः, परिश्रमनु చేస్తున్నాడు, శ్రమిస్తున్నాడు ఇत्यर्थः। तस्य किं रूपं भवति? श्रान्तम्, అలసిపోవడం। శమధాతోः किं भवति? शान्तं। यद् वयं शान्तिः इति शब्दं शृणुमः तदपि एतदेव शमधातोः एव अस्ति। शान्तं वातावरणं, शान्तिः अस्ति सर्वत्र इत्यर्थः। क्रमधातुः, क्रमधातुः किं रूपं भवति? क्रान्तम्। एतदेकम् उदाहरणं कोऽपि वक्तुं शक्नोति? तेलुगुभाषायामपि प्रसिद्धमस्ति एतत्। चिन्ताक्रान्तं। चिन्ताक्रान्तम्, आक्रान्तम्, आक्रमिంచడం తెలుగు భాషాయాం వదస్తి। एतदेव पदम् आक्रमिంచడము, आक्रान्तं। विक्रान्तं, संक्रान्तिः, संक्रमणम् इतः एव अस्ति। संक्रमणम् इति धातुः इतः एव अस्ति। संक्रान्तं, संक्रमिంచడం। यथा దాటడం అని అర్థం కదండి? न సంక్రమించడం, చేరుకోవడం। यथा ज्वरः, मलेरिया ज्वरः मशककारणेन संक्रान्तं भवति। एवं प्रयोगः भवति तस्य। ఒక చోట నుంచి विक्रान्त महोदय, विक्रान्त विक्रान्तः इत्युक्ते पराक्रमः इत्यर्थे अस्ति। वि इति उपसर्गकारणेन तस्य विक्रान्तम् इति पराक्रमः इत्यर्थे आगच्छति। सामान्यक्रमधातोः अर्थः संक्रमिంచడం, एकस्मात् स्थानात् अपरस्य स्थानस्य प्राप्तिः। क्रमु विस्तारे इति धातुः, धातुः क्रमु विस्तारे। అంటువ్యాధులు ఒక చోట నుంచి ఇంకో చోటకి సంక్రమిస్తాయి అంటాం కదా, తత్ర ఏషः एव धातुः। స్పష్టం వా అర్థः? మహోదయ, క్రాంత అంటే విస్తరించడం అండి? ఆం, సత్యం। శ్రాంత అంటే అండి? శాంతం, శ్రమించడం, కష్టపడడం। సహ అత్యంతం పరిశ్రాంతः अस्ति इति वदन्ति। इत्युक्ते కష్టపడ్డాడు। तेन అత్యంతం పరిశ్రాంతం इत्युक्ते तेन बहु कष्टं कृतम् इत्यर्थः। परिश्रमः श्रमधातोः मूलपदम्। अग्रे 12 अनन्तरम् एकम् उदाहरणमस्ति, पश्यन्तु। वपधातुः, वपति। कृषकः कृषिक्षेत्रे बीजानि वपति, अंकुरानि वपति। बीजाలను ఆరోపించడము, నాటడము ఇత్యర్థः एतस्य। नाम भूमौ बीजानाम् आरोपणं, सस्यानाम् आरोपणं, लघुवृक्षाणाम् आरोपणं यदस्ति सः वपधातुः, वपति इति। तस्य किं रूपं भवति? उप्तं। ఇక్కడ వకారము ఉకారంగా అచ్చుగా మారుతుంది। तेन उप्तं इति पदं भवति। उदाहरणं स्वपिति,
निद्रां करोति इति अस्ति, स्वपिति इति अस्ति, तस्य किं रूपं भवति? सुप्तं, तेन सुप्तं, तेन निद्रा कृता इत्यर्थः। अग्रे एतेषां सर्वेषां धकारः आगत्य तिष्ठति, धा भविष्यति। यथा कृद् धातुः, क्रुध्यति इति क्रियापदं, तस्य किं रूपं भवति? क्रुद्धम्। इदानीं सिद्ध धातोः सिद्धं, वृद्ध धातोः वृद्धं, पेरिगणम् इत्यर्थः। वर्धते इति धातुः वृद्धम्, अभिवृद्धम्, अभिवृद्धि चेन्दिनदि। अग्रे षोडशसंख्या धातुः, तः पूर्वमस्ति दहति, काल्चिवेडं दहति, तस्य किं रूपं भवति? हकारस्य स्थाने गकारः आगच्छति, दग्धं, दहति दग्धं। स्निह्यति, स्निग्धं, स्निह्यति स्नेहं चेयडं। दुहति, दुहति इत्युक्ते पालु पितगडम्, आवु नुंचि पालु तीस्तारु कदा तदेव अग्रे दुग्धम् इति पालु इत्यर्थे प्रसिद्धं जातम्। वस्तुतः दुग्धम् इत्युक्ते पालु पितकडमु इत्यर्थः। तद् दुग्धम् इत्यर्थे क्षीरम् इत्यर्थे प्रसिद्धं जातमस्ति। अस्तु, अग्रिममस्ति शकारान्तधातुः। हकारान्तधातुषु वयं दृष्टवन्तः दग्धं, स्निग्धं, दुग्धम् इति। धकारान्तधातुषु दृष्टवन्तः क्रुद्धं, सिद्धम् इति। इदानीं शकारान्तधातुः, तत्र किं भवति? नश, नष्टं, विष, विष्टं, प्रविशति, प्रविष्टम् इति वयं वदामः खलु, तदेव प्रविशति, प्रविष्टं। पश्यति, दृष्टम्। एतानि रूपाणि किं भवति? कुमारी महोदय वदतु। दृश्य అంటే దృష్టం కదా మహోదయ? तदेव दृश्यधातुः, तस्य क्रियापदं पश्यति, तस्य रूपं भवति दृष्टं, दृष्टवान्, दृष्टम्। एते सर्वेपि एकरूपेण सामान्यधातवः, इत्युक्ते धातौ परिवर्तनं न भवति, यथा अस्ति तथैव भवति। इदानीं वयम् अग्रे एका पेटिका अस्ति, पेटिकायां पश्यामः, तत्र बहु परिवर्तनं भवति। यथा धा धातुः, दधाति इति धातुः अस्ति। ददाति इत्युक्ते इवडं, दधाति इत्युक्ते पोषिंचडमु, पालिंचडमु इत्यर्थः। तस्य किं रूपं भवति पश्यन्तु? हितं। किं रूपं? हितं। हितम् इत्यत्र कः धातुः अस्ति? धा। हि इति दृष्ट्वा हि धातुः, हा धातुः इति न चिन्तनीयम्। अत्र मूलधातुः धा, तस्य परिवर्तितं रूपं हितम् इति। एवमेव पच धातुः, पच इति धातुः, पच धातोः रूपं किं? पक्वम्। पक्वम् इत्यत्र एका कथा प्रसिद्धा अस्ति, प्राचीनपाणिनेः कथा, तदग्रे वदिष्यामि, तत् समाप्य। पक्वम् इति। रमुधातुः, रमते, रामः इत्यादिषु रमधातुः अस्ति खलु, तस्य किं रूपं भवति? रतं। रतम् इति शब्दस्य अर्थः अस्ति आनन्दम् अनुभूतवान् इत्यर्थः। चलनचित्रदर्शनेन सः रतः अस्ति, सन्तोषम् अनुभूतवान् अस्ति। पयोहिमखादनेन बालाः अत्यन्तं रताः सन्ति, इत्युक्ते सन्तुष्टाः सन्ति इत्यर्थः। रमुधातोः अर्थः आनन्द अनुभूतिः, सन्तोषप्राप्तिः इत्यर्थः। अग्रे अस्ति पृच्छति धातुः। धातुः कः? पृच्छति। तस्य किं रूपं? पृष्टवान्, पृष्टम् इति। अग्रे
वहति वहतः वहन्ति इति धातुः तस्य किं रूपम् ऊढम् ऊढम् वूढम् इति रूपं भवति सः भारम् ऊढवान् तेन भारः ऊढः मोयबडिनदि इत्यर्थः अग्रे जनधातुः जायते इति रूपं वयं जानीमः जन्म प्राप्नोति इति तस्य किं रूपं जातम् ఈ విధంగా జరిగింది ఇత్యర్థేపి జాతం ఇది భవతి అద్య ప్రాతఃకాలే పూజా జాతా సంపన్న జరిగింది ఇత్యర్థేపి జాతం ఇది పదస్య ప్రయోగः లోకే ప్రసిద్ధः अस्ति एतत् कार्यं जातमस्ति भोः इति वदन्ति इत्युक्ते ఈ పని అయిపోయింది జరిగిపోయింది इत्यर्थेपि जातम् इति शब्दस्य प्रयोगः अयोध्यायां रामः जातः इति प्रयोगः अपि अस्ति पुट्टाडु इत्यर्थः अपि अस्ति अग्रे अस्ति स्तः सन्ति इत्यस्य क्तरूपं किम् भूयते भूतं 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 संस्कृतभाषायां भूतम् इति शब्दस्य अर्थः दय्यमु राक्षसुडु इत्यर्थः न जरिगिंदि इत्यर्थः सृजधातुः तस्य किं रूपं జరిగింది అనండి మహోదయ సత్యం జరిగింది అయిపోయింది భూతం జాత జాత అంటే కూడా జరిగింది జరిగింది పుట్టాడు రెండు అర్థాలు ఉన్నాయి సృజధాతోః రూపం కిం సృష్టం సహ ధాతోః రూపం కిం सोढम् सोढं सोढवान् कर्तरि सोढवान् कर्मणि सोढं కష్టము అనుభవించాడు सोढवान् इत्यर्थः सहते सहिंचडमु इत्यर्थः वचधातोः किं रूपम् इति पठितवन्तः वयम् उक्तवान् उक्तम् इति पठितवन्तः सम्यक् बन्ध धातुः बध्नाति कट्टिवेयडं तस्य किं रूपं भवति बद्धम् यशोदा कृष्णं रज्जुना बद्धवती यशोदया कृष्णः रज्जुना बद्धः कृष्णः यशोदया बद्धः इति प्रयोगः अग्रे कृष धातुः कर्षति इति धातुः तस्य किं रूपं कृष्णम् आकर्षति आकृष्टं कृष्टम् इति धातुद्वयमपि समानमस्ति उपसर्गभिन्नः अस्तु एतावत्पर्यन्तं वयं रूपाणि पठितवन्तः अर्थं तु ज्ञातवन्तः अत्र कोऽपि प्रश्नः अस्ति कस्यापि महोदय सृष्टं सृष्टं सृष्टिशब्दः एव सृजिंचडमु इत्यर्थः सृजति इति धातुः परब्रह्म लोकं सृष्टवान् ब्रह्मणा एषः लोकः सृष्टः इति प्रयोगः भवत्या प्रश्नः पृष्टः महोदय तद् महोदय विशते అంటే ప్రవిశతే అని అర్థం అండి सत्यम् एकवारं वदामि प्रथमं कृष्टम् इति वदामि यथा संसारमोहे पतितः अर्जुनः कृष्णेन कृष्टः आकृष्टः लागडम् इत्यर्थः एवं विशति इति धातुः प्रविशति इति यद् धातुः अस्ति स एव अस्ति प्रवेशञ्चडमु गमनमु इत्यपि अर्थद्वयमस्ति प्रविष्टं చేరుకోవడం आविष्ट अपि अस्ति किं किं कृपयाविष्टः आविष्टः अपि आ इति उपसर्गद्वयमस्ति आ वि इति उपसर्ग क्षम्यतां विषधातुः आ इति उपसर्गः प्रविष्टः प्रा इति उपसर्गः विषधातुः सत्यं तं तथा कृपयाविष्टम् अश्रुपूर्णं कुलेक्षणम् इति श्लोकः
అదే వీటన్నిటి కూడా తవతు ప్రత్యయాలు అవన్నీ ఉంటాయండి. కేశాం ఈ రూపాలకు కూడా తవతు ప్రత్యయాలు ఉంటాయండి. తవతు త్వం ప్రత్యయ ఇవి ఉంటాయి కదా, ఇవన్నీ వస్తాయి ప్రత్యయాలు. ఏకవరం వదామి. సహా అంటే సుమ్ అని వస్తుంది కదండి. వదామి ఏకవరం. భవతः ప్రశ్నम् అవగतवान्, जागरूकता अवगच्छन्तु. अत्र अंशद्वयमस्ति, एकः धातुः, एकः प्रत्ययान्तशब्दः. धातूनां दशलकाराः भवन्ति. क्त्वा तुमुन् ल्यप् तव्यत् अनियर् तवतु क्ता एवं सर्वेपि प्रत्ययाः सर्वेषां धातूनां सन्ति. ఈ ప్రత్యయాలు ఏవైతే అనుకున్నామో అన్ని ధాతువులకు వస్తాయి. అంటే ధా, వహ, సహ అనేటువంటి ఈ పట్టికలో ఉన్న మొదటి భాగానికి అన్ని ప్రత్యయాలు 10 లకారాలు వస్తాయి. నేను లేదని చెప్పింది ఏమిటంటే రెండవ ప్రత్యయం. కొన్ని చోట్ల ప్రత్యయము చేర్చిన తర్వాత మళ్ళీ అది ధాతు అవుతుంది. అటువంటి చోట మళ్ళీ అన్నీ వస్తాయి. ఉదాహరణ కోసము పఠధాతు, పఠతి, పఠతః, పఠంతి, దశలకారాः. క్త్వా తుమున్ ల్యప్ తవ్యత్ అనియరు తవతు క్త ఏవం రూపాణి భవంతి. ఇదాनीं तस्य णिच् प्रत्ययं कुर्मः. पाठयति, सः पुनः धातुः भवति. तदानीं पुनः दशलकाराः, पुनः क्त्वा तुमुन् ल्यप् तवतु क्ता एवं रूपाणि भवन्ति. यथा पठति, पठतः, पठन्ति, पाठयति, पाठयतः, पाठयन्ति, लकाराः समाप्ताः. पठित्वा, पाठयित्वा भेदः अस्ति. पठितुं, पाठयितुं, पठितवान्, पाठितवान्, पठितं, पाठितम् इति रूपद्वयं भवति. तत्र पा इत्यत्र दीर्घवदनस्मि, तत्र णिच् प्रत्ययः अस्ति. णिच् प्रत्ययानन्तरं पुनः लकाराः प्रत्ययाः अपि सर्वेपि भवन्ति. तथा अत्र नास्ति. यतः धातुः धा अथवा सः दृश् इति धातुः, तत्र एषः प्रत्ययः यदा भवति एतद् विशेषणं भवति. कर्मपदस्य विशेषणम् इत्येव. पुनः धातुः न भवति. पुनः धातुः कदा भवति? णिच् प्रत्यये भवति. एवम् अन्यप्रत्ययाः सन्ति तदा भवति, किन्तु तथा अत्र नास्ति व्यवस्था. कृष्णमहोदय, मम प्रश्नस्य उत्तरस्य समाधानम् अवगतवान् खलु? अवगतं महोदय. अतः नास्ति इति उक्तवान्. कस्य? सोढम्, ऊढं, दृष्टं, कृष्टम् इत्यस्य पुनः रूपं नास्ति. मूलभागः यः धातुः अस्ति, सहते, सोढ्वा, सोढुं, सहिष्यति, एवं तस्य सह धातोः दशलकाराः क्त्वा तुमुन् ल्यप् तव्यत् अनियर् तवतु क्ता एतानि सर्वाणि सन्ति. सोढम् इत्यस्य पुनः अग्रे नास्ति. केवलं पुंलिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्गरूपाणि, एकवचन, द्विवचन, बहुवचनरूपाणि भवन्ति इति भेदः. अत्र कस्यापि प्रश्नः अस्ति वा? महोदय, इदानीं मतं हतम् अनुस्वार आगच्छति वा महोदय? अनुस्वारः वा मकारः वा कदा कुत्र किं लेखनीयम् इति वयं पठितवन्तः. अनुस्वारस्य लेखनं कस्य आधारेण भवति? अग्रिम अक्षरस्य आधारेण. आं महोदय. यदि मतम् अनन्तरं स्वरः अस्ति, मकारः लेखनीयः. व्यञ्जनमस्ति, अनुस्वारः लेखनीयः. तत् लेखनं अग्रिमवर्णस्य आधारेण. अग्रिमः कोऽपि वर्णः नास्ति, अक्षरं नास्ति, किं लेखनीयं? मकारः. मकारः लेखनीयम्. అత ఇది ఇప్పుడు అచ్చు సున్నా రాయాలా, మకారం రాయాలా అంటే దానికి సమాధానం లేదు. దాని తరువాత ఉన్న అక్షరాన్ని బట్టి మా రాయాలా, సున్నా రాయాలా అనేటువంటిది నిర్ణయము రాసే వ్యక్తి చేసుకోవాలి. इदानीं मन् इत्युक्ते मत लेखनीयं, मतं लेखनीयम्. इदानीं मतं लिखन्तु दोषः नास्ति खलु. पदमस्ति, अत्र केवलं मूलपदं लिखितवन्तः. प्रातिपदिकम् इति वदामः. राम, कृष्ण इति लिखितवन्तः.
भवन्तः जितं कृतं क्रीडितमिति लिखन्तु, दोषः नास्ति। अन्यथा जिता क्रीडिता कुपिता इति लिखन्तु सद्यः। आं महोदय। पदस्य अभ्यासः एव खलु, दोषः नास्ति। यदा वाक्यरचना भवति तदा जितं वा जितः वा कृतः वा इति विसर्गः वा पुंलिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे तु अस्माभिः प्रयोगः करणीयः। धन्यवादः महोदय। ततः द्वयमर्धम् अस्ति खलु महोदय? किं किं? ततः हा ततः हा तन्न पुंलिङ्गं ततः, सत्यं। ततः తర్వాత ततः इति एकम् अव्ययमस्ति, तस्मात् परम् आतरुवात इत्यर्थे तत् अव्ययम्। अत्र तेन ततम् इत्युक्ते तेन सर्वत्र व्याप्तम् इत्यर्थः। पदद्वयमस्ति, किन्तु अत्र ततं सर्वदा नपुंसकलिङ्गे एव भवति, ततः इति पदं न भवति। यतः तनुविस्तारे इति धातुः अकर्मकधातुः, अतः केवलं ततम् इति नपुंसकलिङ्गे एव भवति। अस्तु, अग्रे एतत् प्रकरणम् अभिनयता। इदानीम् अत्र एकं लघु सम्भाषणमस्ति, तस्य अभिनयं करणीयमस्ति। एतद् भवन्तः पठित्वा आगच्छन्तु। श्वः अर्जुनः अस्ति, गीता अस्ति। अर्जुन, गीता, अम्ब इति त्रीणि पात्राणि सन्ति। भवन्तः एतत् पठित्वा श्वः एकवारं नाटक अभ्यासं कर्तुं वयं शक्नुमः। अस्तु, एतद् भवद्भिः पठित्वा आगन्तव्यम्। अतः इदानीम् अहं तद् न स्पृशामि। अग्रे अष्टमपाठे तृतीय अभ्यासः एकवारं पश्यन्तु। एतदपि प्रकरणम् आश्रित्य वाक्यानि सन्ति, एतदपि भवद्भिः कृत्वा आगन्तव्यमस्ति। किञ्चित् अर्जुनेन दूरदर्शनं दृष्टम्, अर्जुनेन तर्जनं प्राप्तम् इत्यादिकं भवद्भिः करणीयं। दृष्ट्वा पाठं पठन्तु, प्रथमम् अभ्यासं कुर्वन्तु। अग्रे भगवद्गीतायाः श्लोकाभ्यासः। अत्र भगवद्गीतायाः तृतीयाध्यायस्य नाम अस्ति कर्मयोगः। तत्र 36तमे श्लोके अर्जुनस्य कश्चन प्रश्नः अस्ति। अध केन प्रयुक्तोऽयं पापं चरति पूरुषः। श्लोकं जाग्रतया शृणोतु। अध केन प्रयुक्तः अयं पापं चरति पूरुषः इति। 37तमश्लोकात् आरभ्य 40तमश्लोकपर्यन्तम् एतस्य प्रश्नस्य उत्तरमस्ति कृष्णस्य। तान् श्लोकान् भवन्तः उच्चैः पठता श्लोकेषु स्थितानि क्तप्रत्ययान्तरूपाणि एकत्र सङ्गृह्णन्तु इति कार्यं कर्तुं शक्नुवन्ति सर्वेपि? एतत् कृत्वा अग्रिमकक्षायां वयं मिलामः। अस्तु, इदानीं पुटसङ्ख्या अस्ति 94, पुटसङ्ख्या 94। तर्हि इदानीं भवतां कृते गृहकार्यमस्ति। श्वः परश्वः दिनत्रयं विरामः, अतः सम्भाषणं पठनीयं। सम्भाषणपठनानन्तरं भवद्भिः एषः अभ्यासः, भगवद्गीतायाः श्लोकाभ्यासः अपि करणीयः अस्ति। एतत् कृत्वा आगच्छामः। इदानीं 94तमपुटे अयं क्तप्रत्ययः यथा कर्मणि भावे च अर्थे तथा कर्तरि अपि अर्थे सम्भवति। कर्तरि प्रयोगेपि अस्य प्रयोगः भवति। तद्वयम् इदानीं पश्यामः। एतदहम् आदौ उक्तवान्, तस्य इदानीं रूपं पश्यन्तु। कर्तरि प्रयोगः यथा अकर्मकधातोः कर्तरि क्तप्रत्ययः भवति। नाम प्रथमं किम्? अकर्मकधातोः कर्तरि प्रयोगः भवति। प्रथमः नियमः, यथा वयं निच् प्रत्यये सकर्मक अकर्मकव्यवस्थां ज्ञातवन्तः, तत्र सकर्मकधातूनाम् अकर्मकधातूनां निच् प्रत्यययोगे कर्तृपदं द्वितीयाविभक्तिं प्राप्नोति इति पठितवन्तः। तथा अकर्मकधातुः यदा भवति तस्य प्रयोगे कर्तरिप्रयोगः। कर्तरिप्रयोगः इत्युक्ते किं भवति? लक्षणं
कर्तुः यः नियमः अस्ति नाम कर्ता यदि पुंलिङ्गे अस्ति एतदपि पुंलिङ्गे भवति कर्तृपदं यदि स्त्रीलिङ्गे अस्ति एतदपि स्त्रीलिङ्गे भवति कर्तृपदं यदि नपुंसकलिङ्गे अस्ति एतत् पदमपि नपुंसकलिङ्गे भवति यथा बालः हसितः बाला हसिता गीता हसिता छात्रः चेत् किं भवति हसितः शिशुः हसितः एवं प्रयोगः भवति एवमेव भावे अपि भवति कारणं भावे भवति वा कर्मणि भवति वा भावे भवति महोदय किमर्थं अकर्मकधातुः भावे एव भवति अकर्मकधातूनां कर्मणि प्रयोगः नास्ति अकर्मकधातूनां भावे प्रयोगः अस्ति अतः अकर्मकधातवः ये सन्ति तेषां प्रयोगः द्विधा రెండు రకాలుగా చేయొచ్చు కర్తరి अपि प्रयोगः भवति भावे अपि भवति यथा बालः हसितः अथवा बालेन हसितं ఈ రెండిటిలో తేడా ఏమిటి బాలః హసిత అనేటువంటి కర్తరి ప్రయోగం బాలేన హసితం అనేటువంటిది భావే ప్రయోగం ఎక్కడ భేదం వస్తుంది అంటే కర్తరి ప్రయోగంలో కర్తృపదము పుంలింగం అయితే క్రియాపదం అపి పుంలింగంలో ఉంటుంది కర్తృపదం స్త్రీలింగంలో ఉంటే క్రియాపదం కూడా స్త్రీలింగంలో ఉంటుంది కర్తృపదం నపుంసకలింగం అయితే క్రియాపదం కూడా నపుంసకలింగమై ఉంటుంది यदि एकवचनम एकवचनम कर्तृपदस्य द्विवचनम एतस्यापि द्विवचनम कर्तृपदस्य बहुवचनम तर्हि एतस्यापि बहुवचनम इति नियमः तर्हि भावे प्रयोगे किं भवति परिवर्तनद्वयं किं गीता भगिनी वदतु नपुंसकलिङ्ग एकवचनरूपं भवति कर्तृपदं तृतीया विभक्तौ भवति क्रियापदम् एतद् हसितमिति सर्वदा नपुंसकलिङ्ग एकवचने एव भवति इति नियमः अत्र आधाररूपेण पूर्वतन अभ्यासस्य एकम् उदाहरणं दत्तमस्ति बालेन हसितं तस्य लङ्लकारप्रयोगः कथं भवति बालेन अहस्यत ఇదే కర్తరి ప్రయోగంలో ఎలా చేస్తాం లంగ్లకారంలో బాలః అహసత్ అహసత్ అగచ్చత్ అపఠత్ అలిఖత్ ఇవ బాలః అహసత్ బాలేన అహస్యత అదే తప్రత్యయమస్య బాలః హసితః బాలేన హసితం इति वाक्यद्वयं भवति वाक्यद्वयस्यापि भावः समानः प्रयोगः भिन्नः तावदेव अस्तु इदानीम् एतस्य अभ्यासः अत्र अस्ति అంటే మొదటి నియమం మనం చదువుకునేది ఏమిటి తప్రత్యయము కర్తృర్థంలో ఎక్కడ వస్తుంది కర్మార్థంలో భావార్థంలో అన్ని చోట్ల ఉంది అన్ని ధాతువులకు కానీ కర్తృర్థంలో విశేష సందర్భంలోనే వస్తుంది మొదటి సందర్భం ఏమిటి అకర్మక ధాతువులు అన్నింటికి కర్తరిలో కూడా ప్రయోగం చేయొచ్చు భావేలో కూడా ప్రయోగం చేయొచ్చు రెండు రకాలు కూడా దోషము జరగదు ఏతస్య ఆధారేణ అభ్యాసం కుర్మః పూర్వోక్తాని త్రివిధాని అపి వాక్యాని అత్ర దర్శితాని సంతి యథా భాండాని జాతాని భాండాని మృతాని ఫలం పతితం ఫలం పతితం కర్తరిలో ఉందా భావేలో ఉందా కర్తరి భావేలో ఉన్నట్టు కూడా అనొచ్చు కదా ఫలం ఏకవచనం నపుంసకలింగం ఫలం ప్రథమా విభక్తిలో ఉంది విభక్తిలో ఉండాలండి ఫలం ప్రథమా విభక్తిలో ఉంది కర్త ప్రథమా విభక్తిలో ఉంటే అది కర్తరి ప్రయోగం ఏవం భావే ప్రయోగంలో అయితే తృతీయలో ఉండాలి ఫలేన పతితం అనేటువంటి పుష్పం వికసితం వానరః స్థితః వానరః తిష్టతి వానరః స్థితః దీన్నే భావే ప్రయోగంలో కూడా చేయొచ్చు ఇలా అయినా చేయొచ్చు అలా అయినా చేయొచ్చు రెండు రూపాలు కరెక్టే భాండాని జాతాని భాండైః జాతం నపుంసకలింగ ఏకవచనే ఏవ భాండాని మృతాని కర్తరి తస్య భావే ఋతం भाण्डैः मृतं फलं पतितं तस्य भावे प्रयोगे फलेन ఫలేన పతితం
पुष्पं विकसितं भावे प्रयोगः पुष्पेण पुष्पेण विकसितं वानरः स्थितः भावे प्रयोगः वानरेण स्थितं एवमेव भावे लङ्लकारस्य प्रयोगः अस्ति भाण्डैः जातं भाण्डैः अजायत भाण्डैः मृतं भाण्डैः अम्रियत ఇక్కడ అజాయత ఏకవచనమా బహువచనమా ఏకవచనం. ఏకవచనం ఎందుకని భాండైహి బహువచనం కదా అది భావే ప్రయోగం. భావే ప్రయోగం. భావే ప్రయోగే సర్వపదం. క్రియాపదం సర్వదా ప్రథమ పురుష ఏకవచనే ఏవ భవతి సుందరం నపుంసకలింగం కూడా కదా మహోదయ. కిం కిం నపుంసకలింగంలో కూడా ఉంటుంది కదా మహోదయ. నపుంసకలింగం ఇది క్తాక్ తవతు అయితేనే ధాతువు ఉండదు కదండి. లంగ్లకారంలో నపుంసకలింగం ఉండదుగా ధాతువుకి లింగాలు ఉండవు. అవును మహోదయ. లకారాల్లో లింగ వ్యవస్థ ఉండదు పురుష వ్యవస్థ కుమారి భగిని అవగతవతి ఖలు అవును మహోదయ. ఏవ ఫలేన అపత్యత ఫలేన పతితం ఫలేన అపత్యత అపశ్యత పుష్పేణ వికసితం పుష్పేణ వ్యకసతం వ్యకస్యత వానరేణ స్థితం వానరేణ అస్థీయ వానరేణ అస్థీయత స్థీయతే అస్థీయత కస్యతే అకస్యత పత్యతే అపత్యత ఈ రూపాన్ని మనం ద్వితీయ సోపానంలో చదువుకున్నాం ఇవన్నీ ఇదాनीं प्रश्नः अस्ति कस्यापि अत्र गीता भगिनी प्रश्नः अस्ति वा మహోదయ స్థితః ఇచ్చతే అక్కడ ఉండడం అనే వానరేణ ఉండబడినది ఉన్నాడు ఉండబడినది వానరః స్థిత వానరం అక్కడ ఉన్నాడు వానరేణ స్థితం వానరుడి చేత అక్కడ ఉండబడినది తథా అనువాదः సుందరతయా न भवति భావः కः కోతి అక్కడ ఉంది కోతి చేత అక్కడ ఉండబడినది ఇది అనువాదः శబ్దానువాదः సర్వభాషాసు సుందరతయా न भवति ज्ञातं वा మహోదయ ధన్యవాదः మహోదయ. इदानीं यथोदाहरणं भावार्थकक्तान्तघटितानि वाक्यानि कर्तृर्थक्तान्तघटिकतया परिवर्तयति इत्युक्ते भावे प्रयोगे वाक्यमस्ति तत् कर्तरि परिवर्तनीयं किमपि न करणीयं कर्तृपदस्य प्रथमविभक्तिः करणीया क्रियापदं तदनुसारं परिवर्तनीयं भाण्डैः जातं भाण्डशब्दः बहुवचने अस्ति नपुंसकलिङ्गम् अतः भाण्डानि नपुंसकलिंग बहुवचनं जातानि वृक्षेण कंपितं प्रथमविभक्ति वृक्षः कंपितः कर्तृपदाన్ని మార్చేస్తే దాన్ని బట్టి క్రియాపదం కూడా మార్చడం తేలిక వృక్షేణ వృక్షः కంపితः పక్వఫలైః పతితం పక్వఫలాని పతితాని సుందర బాలికయా హసితం బాలికా హసిత. సుందరం బాలికా హసితా लकार रूपमपि वदतु महोदय. లంగ్లకారం అహసత్ अहसत् అహసత్ కర్తరి కదా రాయాల్సింది అహసత్ అనేది లంగ్లకారం కర్తరి చెప్పాను అహస్యత అది భావే ప్రయోగం గీతా భగిని అవగతవతి వా आं महोदय. इदानीं कर्तरि अस्माकं विशेषाभ्यासः चलति कर्मणि अपि भावे अपि वयं कर्तुं शक्नुमः दोषः शिशुभिः रुदितं शिशुवः रुदिता. शिशवः गुरवः इव शिशवः शिशुवः न మహోదయ బాలకైన హసితమపి అస్తి మహోదయ. तत् समाप्तं बालकः क्षम्यतां बालकेन हसितं तस्य किं भवति बालकः हसितः बालकः हसितः शिशुभिः रुदितं शिशवः रुदिताः. शिशवः रुदिताः शिशवः రెండోది ఊరాదు గురవహ లాగా శిశవః రుదితాः వృక్షేణ వృద్ధం వృక్షः వృద్ధः. వృక్షः అండి వృద్ధः మాత్రా కుపితం మాతా మాతా పితా మాతా కుపితా మాతా మహ్య దేవాలయే స్థితం
మాతామహి దేవాలయే దేవాలయే స్థితా. స్థిత మాతామహి దేవాలయే స్థిత. బాలేన ధావితం. బాలః ధావితః. బాలః ధావితः. చోరేణ భీతం. చోరః భీతః. चोरः भीतः. तर्हि वयम् एकं नियमं पठितवन्तः. अकर्मकधातूनां क्तप्रत्ययः भावेपि भवति कर्तरि अपि भवति. అంటే చోరేణ హసితం అన్నా తప్పు లేదు, చోరహ హసిత అన్నా కూడా తప్పు లేదు. కానీ మిగిలిన ధాతువుల దగ్గర అలా చేయడానికి లేదు. ఇప్పుడు రెండవ నియమం, గత్యర్థక ధాతవః ఏ సంతి ఏషాం గమనం, మూమెంట్, చలనం, రెండవ స్థానాన్ని చేరుకోవడం, ఉత్తరదేశ ప్రాప్తి అస్తి. తత్రాపి కర్తరి కర్మణి చ భవతి. కర్మణి అని ఎందుకన్నానంటే గమధాతువులన్నింటికీ కూడా కర్మపదం ఉంటుంది కాబట్టి కర్తరి అయినా చేయొచ్చు, కర్మణి కూడా చేయొచ్చు. యథా బాలకः విద్యాలయం గతः, బాలకేన విద్యాలయः గతः इति कर्मणि प्रयोगः. तस्य कर्तरि अपि शुद्धं, बालकः विद्यालयं गतः इति वाक्यं. गत्यर्थकधातोः क्तप्रत्ययः कर्तरि अपि भवति. గమనం ఇది ఏషాం అర్థः ते గత్యర్థకాः. నిచ్ ప్రత్యయంలో కూడా మనము ఇది చదువుకున్నాం. గమనం ఇది అర్థः ఏషాం అస్తి ते सर्वेपि गत्यर्थकाः. एतानि उदाहरणानि पश्यन्तु. బాలకः విద్యాలయం గతः. ఏ విధంగా అయితే బాలకः విద్యాలయం గతవాన్ అని కర్తరిలో ఉంటామో బాలకः విద్యాలయం గతः అని కూడా అనేయచ్చు. మిగిలిన ధాతువుల్లో గతः అని అనడానికి లేదు, కర్మని ప్రయోగం చేయాల్సి వస్తుంది. బాలికా విద్యాలయం గతవతి, బాలికా విద్యాలయం గత. అతిథయः గృహం ఆగతవంతः, అతిథయः గృహం ఆగతాः. ఛాత్రः పరీక్షాం ఉత్తీర్ణవాన్, ఛాత్రः పరీక్షాం ఉత్తీర్ణः. ఏతేషు వాక్యేషు స్థూలాక్షరైः ముద్రితాని పదాని గత్యర్థకధాతూనాం క్తప్రత్యయాంతరూపాణి. అత్ర క్తప్రత్యయः కర్తరి అర్థే అస్తి. అత్ర కస్యాపి ప్రశ్నः अस्ति? మహోదయ ఉత్తీర్ణః అంటే కూడా గత్యర్థం అవుతుందండి. తరతి, తరధాతు ఏమర్థము? దాటడం. తరతి అంటే దాటడం. 8వ తరగతిని దాటి 9వ తరగతికి వెళ్ళాడు. ఉత్తీర్ణ శబ్దానికి వాస్తవిక అర్థము 8వ తరగతి పాస్ అయిపోయాడు వాడు. గెలవడం అని అర్థం కాదు అక్కడ ఉత్తీర్ణ అంటే. 8వ తరగతిని దాటాడు, 8 నుంచి 9కి వెళ్ళాడు. ఒక స్థానం నుంచి రెండవ స్థానానికి వెళ్ళడం అంటే గమనము. తరతి నదిని దాటుతున్నాడు, నది ఈ తీరం నుంచి ఆ తీరానికి వెళుతున్నాడు, గమనమేవ అర్థ. ధన్యవాదాలు. संस्कृते कदाचित् एवम् अस्माकं भ्रमः भवति, किन्तु मूलभावः कः इति अवगच्छामः चेत् अर्थः स्पष्टः भवति. శబ్దములో ఉన్నటువంటి అర్థాన్ని తరతి అంటే స్విమ్మింగ్ చేస్తున్నాడు అని అర్థం చేసుకుంటే అది గమనం అనే అర్థం అనిపించదు మనకి. తరతి అంటే ఈ నది ఇటువైపు నుంచి అటువైపుకి చేరుతున్నాడు, నదిని దాటడము తరతి ఇచ్చేసే అర్థ. అంతేగాని ఈదడం అని కాదు. ఈదడం అనే అర్థంలో మనం అర్థం చేసుకోవడం వల్ల చిన్న అలాగే ఉత్తీర్ణ అనేటువంటిది కూడా 8వ తరగతిని దాటి 9వ తరగతికి వెళ్ళుతున్నాడు. 8వ తరగతి దాటడం జరిగింది ఇక్కడ. తత్ర ఉత్తీర్ణ ఇత్యత్ర గమనం ఇత్యేవ అర్థः. अन्यः कोऽपि प्रश्नः अस्ति कस्यापि? अस्तु, इदानीम् अग्रे अभ्यासः. अष्टमपाठस्य षष्ठः अभ्यासः. यथोदाहरणं कर्मार्थकक्तान्तघटितानि वाक्यानि कर्तृर्थकक्तान्तघटिततया परिवर्तयत. ముందర అకర్మక ధాతువులు తీసుకున్నాం కాబట్టి కర్తృపదం క్రియాపదం మారిస్తే సరిపోయేది. ఇక్కడ కర్మపదం కూడా మార్చాల్సి వస్తుంది జాగ్రత్తగా. ఛాత్రేణ విద్యాలయః గతః, ఛాత్రః విద్యాలయం గతః. ముందరి వాక్యంలో కర్తృపదం తృతీయలో ఉంది, కర్మపదం ప్రథమలో ఉంది,
క్రియాపదం కర్మానుసారం ఉంది. ఇప్పుడు మార్చాల్సింది ఏమిటిది? కర్తృపదాన్ని ప్రథమలోకి మార్చాలి, కర్మపదాన్ని ద్వితీయలోకి మార్చాలి, క్రియాపదం కర్తృపదాన్ని అనుసరించి రాయాలి. ఇది త్రీణి పరివర్తనాన్ని సంతి జాగ్రత్త పశ్యంతు. ఛాత్రేణ ఛాత్రః, విద్యాలయః విద్యాలయం, గతః గతః. అక్కడ విద్యాలయం పుంలింగం కాబట్టి సమస్య లేదు. తర్వాత వచ్చే చోట పుంలింగం నపుంసకలింగం మార్పు ఉంటాయి కాబట్టి గతః అనేది గతం అవ్వచ్చు, గత అవ్వచ్చు, గతాని అవ్వచ్చు, గతాహ కూడా అవ్వచ్చు. జాగరూకతయా వయం అభ్యాసం కుర్మః. రామేణ వనం గతం. వాక్యం కః వదతి? రామః వనం గతః. రామః వనం గతః. సుందరం. సీతయా రామః అనుగతః. సీతా రామం అనుగతః. సమీచీనం. సీతయా రామః అనుగతః. సీత చేత రాముడు అనుసరింపబడ్డాడు. సీత రామం అనుగత. స్త్రీలింగే భవతి. కర్తృపదం సీతా స్త్రీలింగే, అనుగత अपि స్త్రీలింగే భవతి. అగ్రే లక్ష్మణేన రామः అనుసృతः. లక్ష్మణः రామం అనుసృతः. లక్ష్మణः రామం అనుసృతः. సమీచీనం. తేన గ్రామः వ్రజితः. సహ గ్రామం వ్రజితః. వ్రజితः ఇత్యుక్తే చేరుకోవడం. వ్రజగతౌ గమనమేవ గచ్చతి వ్రజతి ద్వయోः అర్థः సమానः. భక్తైః భవసాగరः తీర్ణः. భక్తాః భవసాగరం తీర్ణాః. భక్తాః భవసాగరం తీర్ణాః బహువచనం. అతిథిభిః గృహం ఆగతం. అతిథయః గృహం ఆగతాః. సమీచీనం. అస్మాకం గృహం అతిథయः ఆగతాः సంతి. సుందరం. ఛాత్రేణ గ్రంథాలయः యాతः. ఛాత్రः గ్రంథాలయం యాతः. సుందరం. ఛాత్రः గ్రంథాలయం గతः యాతः ద్వయోः अपि अर्थः समानः. कपिभिः सागरः तीर्णः. కపయః సాగరం తీర్ణాః. కపయः సాగరం తీర్ణాః. సుందరం. గోవిందేన కష్టం అతీతం. గోవిందः సమీచీనం. గోవిందః అతీతః. కష్టశబ్దः నపుంసకలింగే నపుంసకలింగే. గోవిందేన కష్టం కష్టం అతీతమితి వాక్యం. గోవిందः కష్టం అతీతः इति. బాలికయా సంగీత పరీక్షా ఉత్తీర్ణా. బాలికా సంగీత అత్ర ద్వితీయ భవతి. బాలికయా इति स्थाने బాలికా సంగీత పరీక్షాం ఉత్తీర్ణా. అక్కడ కొంచెం ద్వితీయ భక్తి ధ్యానం కాన్సన్ట్రేట్ చేయాలి. तर्हि अन्तिमवाक्यं बालिकया सङ्गीतपरीक्षा उत्तीर्णा इति वाक्यं. बालिका सङ्गीतपरीक्षाम् उत्तीर्णा इति. इदानीं प्रश्नः अस्ति कस्यापि? महोदय. प्रसाद महोदय वदतु. घटितमपि क्ता प्रत्ययः चेत् धातुः कः? घटधातुः. घटते घटति इति धातु उभयपदी धातुः अस्ति. कोऽर्थः? जरीनदी इत्यर्थः. धन्यवादः. యోగము అనే అర్థం కూడా ఉంది. కలవడం, ఇలా కలిసినది ఇత్యర్థ अपि अस्ति. घटधातुः अस्ति. घटति घटम् ఉంది కదా తెలుగులో. घटः घटधातोः निष्पन्नं. घटं कथं भवति? मृत्तिकायाः मेलनस्य योगस्य स्वरूपम् इति. कलवडम् इत्यर्थः अपि अस्ति. अत्र यम् इति अस्ति. सा भगिनी मैक् आन् कृतवती. हरि ओम्. మహోదయ క్షమ్యత మహోదయ చూసుకోలేదు. బుక్ అవధానం కరోతు कृपया. यतः ममापि किञ्चित् उच्चैः वक्तव्यं भवति. भवतु. इदानीं
श्लिशादयः केचन धातवः सन्ति, अत्र सूची दत्ता अस्ति। श्लिश, शीङ्, स्था, आस, वस, जन, रुह, जीर्, जीर्णम् इत्यादयः धातवः। एते धातवः सन्ति श्लिशादयः धातवः। कति? श्लिश 1, शीङ् 2, स्था 3, आस, वस, जन, रुह 8 धातवः सन्ति। एतेषां प्रयोगः कर्तरि अपि भवति, भावे अपि भवति इति ज्ञातव्यम्। यद्यपि अत्र केचन धातवः सर्वेपि सकर्मकधातवः एव सन्ति, अकर्मकः कोऽपि नास्ति। सकर्मकधातवः किन्तु गमनार्थकधातवः न सन्ति, तथापि कर्तरिक्तं भवति। यथा हरिः लक्ष्मीम् आश्लिष्टः, कर्मणि भावे कर्मणि प्रयोगे हरिणा लक्ष्मी आश्लिष्टा, हरिणा लक्ष्मी आश्लिष्टा इति प्रयोगः कर्मणि। हरिः लक्ष्मीम् आश्लिष्टा, आश्लिष्ट దగ్గరికి తీసుకోవడం ఇత్యర్థः। विष्णुः शेषम् अधिशयितः इति पदम्। एतस्य कर्मणि कथं भवति? विष्णुना शेषः अधिशयितः, शीङ् धातु అంటే నిద్రించడం, అధిశేతే इति धातुः भवति, क्षम्यताम् अधि उपसर्गः, शेते इति क्रियापदम्। विष्णुः शेषम् अधिशयितः, विष्णुना शेषः अधिशयितः इति कर्मणि प्रयोगः। हरिः वैकुण्ठम् अधितिष्ठति इति सामान्यवाक्यं। तप्रत्यये हरिः वैकुण्ठम् अधिष्ठितः, तस्य कर्मणि प्रयोगः भवति हरिणा वैकुण्ठः अधिष्ठितः। भक्तः शिवम् उपासितः, उपासिंचनम् इत्यर्थः। साक्षात् परिचर्यां कृतवान् इत्युक्ते सेवां कृतवान् इत्यर्थः। तर्हि तप्रत्ययः कर्तरि चेत् भक्तः शिवम् उपासितः, कर्मणि चेत् भक्तेन शिवः उपासितः। अग्रे लक्ष्मणः भक्तः हरिदिनं हरिदिनम् उपोषितः, भक्तेन हरिदिनम् उपोषितम् इति कर्मणि प्रयोगः। तत्र हरिदिनम् इति किमस्ति? अस्तु, एतत् दृष्ट्वा वदामि। इदानीम् अग्रिमं वाक्यं पश्यन्तु। लक्ष्मणः రామం అనుజాతః, తరువాత పుట్టాడు. అనుజాయతే ఇత్యుక్తే అనుసరించి పుట్టడం, తర్వాత పుట్టినవాడు. అనుజః అంటాం కదా, ఇదే ధాతు, అను ఉపసర్గ జా ధాతువు. తథా లక్ష్మణः రామం అనుజాతः. తర్हि एतस्य कर्मणि प्रयोगः कथं भवति? लक्ष्मणेन रामः अनुजातः, लक्ष्मणेन रामः అనుజాతః. అనుజాతः. లక్ష్మణుని చేత రాముడు అనుసరింపబడ్డాడు అంటే తరువాత పుట్టడం జరిగింది, రాముని తరువాత ఇది అర్థం. కృష్ణः రథం ఆరూఢ, कर्मणि प्रयोगः कथं भवति? कृष्णेन रथम् आरूढः. कृष्णेन रथः आरूढः. देवः विश्वम् अनुजीर्णः, देवेन विश्वम् अनुजीर्णं. देवेन विश्वम् अनुजीर्णं. विश्वः विश्वः विश्वशब्दः पुंलिङ्गे, अनुजीर्णः अनुजीर्णः एव. विश्वं पुल्लिङ्गं महोदय. विश्वशब्दः पुंलिङ्गे. वस्तुतः विश्वशब्दः उभयलिङ्गं, विश्वः अपि अस्ति विश्वम् इत्यपि अस्ति, द्वयमपि अस्ति, उभयलिङ्गम् अस्ति. वैकुण्ठं महोदय, वैकुण्ठं पुंलिङ्गे. वैकुण्ठः लोकः इत्यर्थे पुंलिङ्गे एव प्रयुक्तः. एते धातवः ये सन्ति श्लिषधातुः, आश्लिष्यति, आश्लिषति इति धातुः. शेते, तिष्ठति, उपरि धातुं पश्यन्तु. स्था इत्युक्ते तिष्ठति, तिष्ठतः, तिष्ठन्ति. आसते इति धातुः, उपासना इत्यर्थे भवति. आसते, आसाते, आसते इति रूपं तस्य. वसति, वसतः, वसन्ति पञ्चमः. जायते, जायेते, जायन्ते पुट्टडं. रुहति,
ఆరోహతి ఆరుహతః ఆరోహంతి ఆరుఢవాన్ ఎక్కడము ఇత్యర్థ జీర్ణః జీర్యతి జీర్యతః జీర్యంతి మామూలు ధాతు ఇది అనుజీర్యతి అనుజీర్యతః అనుజీర్యంతి ఉపసర్గయుక్తం ఏవం ఏతేషాం అష్టధాతూనాం పునః కస్యాపి మైకానस्य वा न एतेषाम् अष्टधातूनामपि प्रयोगः कर्तरि भवति कर्मणि अपि भवति इति ज्ञातव्यम् మహోదయ ఆ. అనుజీర్ణ అంటే మీనింగ్ ఏంటి? అనుజీర్ణ అంటే అన్ని చోట్ల వ్యాపించాడు అని అర్థం రాసింది చూడండి అక్కడ. దేవుని చేత విశ్వమంతా కూడా వ్యాపింపబడినది ఇత్యర్థ. దేవుడు అన్ని చోట్ల వ్యాపించి ఉన్నాడు ఇత్యర్థ కర్మణి ప్రయోగం. అన్యः कोऽपि प्रश्नः? महोदय प्रसाद महोदय वदतु. उपसर्गात् विनापि तप्रत्ययम् एतानि तप्रत्ययान्तानि कर्तरि प्रयोज्यं కర్తరి ఏవ భవంతి, కానీ వీటికి ఉపసర్గరహితమైనటువంటి ప్రయోగాలు తక్కువగా ఉన్నాయి. అందుకని ఉపసర్గ సహితంగా చూపించడం జరిగింది ఇక్కడ. हा అత తావు. अन्यः कोऽपि? भानुमती भगिनी, अन्यः कोऽपि प्रश्नः अस्ति वा कस्यापि? నాస్తి మహోదయ. सुन्दरम्. इदानीम् अवधेयं धातोः कर्मणि भावे च क्तप्रत्ययः भवति भूतकालार्थे. सारं वदन्नस्ति. एतावत्पर्यन्तं वयं ह्यः अद्य च पठितवन्तः. तस्य सारः अत्र अस्ति. धातोः सामान्यरूपेण सर्वेषां धातूनां अन्य धातुవులకు కూడా ఈ రూల్ వస్తుంది. किं क्तप्रत्ययः कर्मणि भावे च भवति एव. यथा वानरेण फलं खादितम् अश्वेन धावितं. कर्मणि प्रयोगे वानरेण ఫలం ఖాదితం అశ్వేన ధావితం. కానీ క్తప్రత్యయము కొన్ని ధాతువులకు కర్తర్థంలో కర్మార్థంలో భావార్థంలో, అంటే కర్మార్థంగా అబ్లిక్ భావార్థం రెండు ఒకటే, ప్లస్ కర్తర్థంలో కూడా వస్తుంది. ఆప్షనల్, రెండు ఆప్షన్లు ఉంటాయి. కర్తరి ప్రయోగంలో కూడా హసితః హసితః అని ఉంటుంది. భావే ప్రయోగంలో కూడా కర్మణి ప్రయోగంలో కానీ అలాగే ఉంటుంది. అవి ఏమిటి అంటే మూడు కండిషన్లు. నెంబర్ 1, అకర్మక ధాతూనాం కర్తరి అపి భవతి భావే అపి భవతి. బాలః హసితః బాలేన హసితం. ప్రత్యయం ఒకటే, కానీ భావే ప్రయోగం కాబట్టి అక్కడ నపుంసకలింగంలో ఉంటుంది. ఇక్కడ కర్తరి ప్రయోగం కాబట్టి కర్తృనుసారం పుంలింగ స్త్రీలింగ నపుంసకలింగ వ్యవస్థ ఉంటుంది. సెకండ్ ఆప్షన్, గత్యర్థకధాతవः ये सन्ति, गमनम् इति ये धातवः सन्ति, तत्रापि क्तप्रत्ययः कर्तरि अपि भवति कर्मणि अपि भवति. यथा गोविन्दः नगरं गतः, गोविन्देन नगरं गतं. गोविन्दः नगरं गतः అన్న చోట గతः అనేటువంటిది గోవిందుడు అర్థము. గోవిందేన నగరం గతం इति वाक्ये गतम् इत्यस्य नगरम् अर्थः. तृतीयः नियमः, श्लिषादयः अष्टधातवः सन्ति, तेभ्यः अपि क्तप्रत्ययः कर्तरि कर्मणि च भवति. यथा हरिः लक्ष्मीम् आश्लिष्टः, हरिणा लक्ष्मी आश्लिष्टा इति प्रयोगः भवति. एषः सारः अस्ति. अत्र कस्यापि प्रश्नः अस्ति? ఆశ్లిష్టः అర్థः ఆశ్లిష్ట దగ్గరికి తీసుకోవడం ఇత్యర్థः. దాన్ని ఏమంటారు? ఆలింగితః ఆలింగితः इति वक्तुं शक्नुमः. చేరదీయడము ఇత్యర్థः अपि अस्ति. అక్కును చేర్చుకోవడం ఏవం అర్థాः सन्ति. ఆలింగనం ఇత్యేవ నాస్తి. యథా పుత్రరూపేణ శిష్యరూపేణ వయం కిం కుర్మः, దగ్గరికి తీసుకోవడం ఇత్యర్థः. कस्यापि कष्टे अस्ति, वयं समीपं स्वीकृत्य तस्य भुजे वा स्कन्धे वा हस्तं स्थापयामः, सोपि आश्लेषणमेव अस्ति. कोऽपि उत्तमकार्यं कृतवान्, तदानीमपि समीपं स्वीकृत्य उत्तमं शबाश् कुर्मः, तदपि आश्लेषणमेव अस्ति. భుజం తట్టడం, భుజం తట్టడము, వారిని దగ్గరికి తీసుకోవడం ఇత్యర్థः अस्ति वस्तुतः. तद् सन्तोषेऽपि भवति, प्रेमापि भवति, कष्टेऽपि भवति, सुखेऽपि भवति, सर्वत्र भवति. वदतु कः प्रश्नः?
शब्दरूपाणि वస్తాయి महोदय धातुः कस्य कस्य शब्दरूपं पृच्छन्ति? स्लिश् धातुకు शब्दरूपाणि ఎలా వస్తాయి మहोदय? शब्दरूपाणि आश्लिष्टः आश्लिष्टौ आश्लिष्टः इति पुंलिङ्गरूपाणि क्तप्रत्यये, किन्तु धातुः खलु आश्लिष्यति आश्लिष्यतः आश्लिष्यन्ति इति रूपं। गच्छति गच्छतः गच्छन्ति इव। अस्तु। शीङ् इत्युक्ते शीङ् शेते शयनं करोति इत्यर्थः, निद्राति। आमाम्। अस्तु, अग्रे अद्य वयम् अत्र एतत् पाठं समापयामः। कृपया एषः अपि अभ्यासः, अष्टमपाठस्य सप्तमाभ्यासः अपि भवद्भिः कृत्वा आगन्तव्यं। जानीता, अस्ति नास्ति, सीता देवालयं दृष्टा, एतद् वाक्यं शुद्धं वा अशुद्धं वा? अशुद्धम्। अशुद्धं। कारणं दृष्टं कर्मपदानां दृष्टधातुः सकर्मकः अकर्मकः नास्ति, गत्यर्थकः नास्ति, श्लिषधातुषु नास्ति। अतः दृष्टः सीता दृष्टा इति कर्तरिप्रयोगः शुद्धः। रामेण सीता दृष्टा इति कर्मणि प्रयोगः शुद्धः। सीता देवालयं दृष्टा इति वाक्यम् अशुद्धं। कारणं ఈ దృశ్యధాతు గత్యర్థకంలోనూ లేదు, శ్లిషలోనూ లేదు, అకర్మక ధాతువుల్లోనూ లేదు. సో ఇక్కడ కర్తరి ప్రయోగం అశుద్ధం. అగ్రే బాలకः గ్రంథం పఠితः, బాలకः గ్రంథం పఠితः. అత్ర గత్యర్థకధాతుः वा పఠధాతుः? न। అకర్మకధాతుः वा? न శ్లిషాదిధాతుः वा? न तर्हि एतदपि वाक्यम् अशुद्धम्। बालकः विद्यालयं गतः, गतः इति धातु अकर्मकः वा? गत्यर्थमण्डि गत्यर्थकः। अतः बालकः विद्यालयं गतः इति कर्मणि प्रयोगः शुद्धः वा अशुद्धः वा? कर्तरि शुद्धं। कर्तरि शुद्धं, कर्मणि अपि शुद्धं. కర్మలో చేసినా కూడా గతః అనేటువంటి ప్రయోగం శుద్ధమే అవుతుంది. ఇక్కడ అన్ని వాక్యాలు 7 వాక్యాలు కూడా కర్తరిలోనే ఉంది. కర్తరి శుద్ధమా అశుద్ధమా అనేటువంటి పరీక్ష జరుగుతుంది. తృతీయ వాక్యం పశ్యండి. లతా పాఠశాలాం గతా, శుద్ధమా అశుద్ధం? శుద్ధం. కిమర్థం? గత్యర్థకత ధాతుః గత్యర్థకः. లతా పాఠశాలాం వీక్షిత, अशुद्धम्। अशुद्धं। किमर्थं? गत्यर्थकः नास्ति, श्लिषादयः नास्ति, अकर्मकः नास्ति। अकर्मकः अपि नास्ति, श्लिषादयः अपि नास्ति, गत्यर्थकमपि नास्ति, अतः न भवति। लता हसिता, शुद्धं। किमर्थं? ఇది అకర్మకం. समीचीनं। हसधातुः अकर्मकः, अतः शुद्धं। विष्णुः गरुडम् आरूढः, शुद्धं। किमर्थं शुद्धं? श्लिषादयः। श्लिषादिगणे अस्ति, उत्तमं। हरिः वैकुण्ठम् अधिष्ठितः, श्लिषादयः शुद्धं। श्लिषादिगणे अस्ति, अतः हरिः वैकुण्ठम् अधितिष्ठति इति कर्तरिप्रयोगः शुद्धः। कर्मणि अपि कर्मणि अपि अस्ति। इदानीम् अत्र कर्तरि अस्ति वा न वा इत्येव अभ्यासः अस्ति। अस्तु, एवम् अष्टमपाठस्य अभ्यासः। अधः गीताश्लोकानां संख्या दत्ता अस्ति। तान् श्लोकान् उच्चैः पठता, तत्र क्तप्रत्ययान्तपदानि पुस्तके लिखन्तु। एतावत्पर्यन्तं वयं गृहकार्यं कृत्वा आगच्छामः। अस्तु, अष्टमपाठस्य अष्टमाभ्यासः 97 पेज् मध्ये 8.8 पर्यन्तं वयं कृत्वा अग्रिममङ्गलवासरे कक्षाम् आगच्छामः। अस्तु, अन्यः कोऽपि प्रश्नः अस्ति कस्यापि? अस्तु, प्रायः प्रश्नः नास्ति, अतः वयम् अत्र अद्यतनकक्षां समापयामः। पुनः मङ्गलवासरे अस्माकं कक्षा भविष्यति। इदानीं शान्तिमन्त्रम् उक्त्वा अद्यतनकक्षां वयं समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः,
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। सर्वेभ्यः नमस्कारः। पुनः धन्यवादाः। ధన్యవాదాలు మహోదయ स्वागतम्। ధన్యవాదాలు మహోదయ. ధన్యవాదాలు మహోదయ. वीडियो धन्यवादः अपलोड महोदय। कृत्वा अहं गणे स्थापयिष्यामि। रात्रौ वा श्वः प्रातःकाले वा करोमि। ధన్యవాదాలు नमस्कारः नमस्कारः। శుభరాత్రి. ధన్యవాదాలు स्वागतम्। यूट्यूब लिंक प्रेषयतु महोदय। तद् अपलोड कृत्वा प्रेषयिष्यामि। धन्यवादः।